देवाय ओम सर्वाय देवाय नमः ओम सर्वाय देवाय नमः ओम नीलानाय देवाय नमः भवत्स देवस्य गणपतये नमः ओम सर्वस्य देवस्य गणपतये नमः ओम ईशानस्य देवस्य गणपतये नमः ओम पशुपतेर्देवस्य गणपतये नमः ओम रुद्रस्य देवस्य गणपतये नमः ओम रुद्रस्य देवस्य गणपतये नमः ओम भीमस्य देवस्य गणपतये नमः ओम महतोर्देवस्य गणपतये नमः ओम भवस्य देवस्य गणपते तर्पयामि सर्वस्य देवस्य गणपते तर्पयामि ईशानस्य देवस्य गणपते तर्पयामि पशुपतेर्देवस्य गणपते तर्पयामि रुद्रस्य देवस्य गणपते तर्पयामि उग्रस्य देवस्य गणपते तर्पयामि भीमस्य देवस्य गणपते तर्पयामि महतोर्देवस्य गणपते तर्पयामि अष्टार्घ्यं समर्पयामि ओम भवस्य देवस्य सुतं तर्पयामि ओम भवस्य देवस्य सुदाय नमः ओम सर्वस्य देवस्य सुदाय नमः ओम ईशानस्य देवस्य सुदाय नमः ओम पशुपतेर्देवस्य सुदाय नमः ओम रुद्रस्य देवस्य सुदाय नमः ओम उग्रस्य देवस्य सुदाय नमः ओम भीमस्य देवस्य सुदाय नमः ओम महतोर्देवस्य सुदाय नमः ओम